अथ अष्टाध्यायी रुद्रे सप्तमोऽध्यायः। ॐ उग्रश्च भीमश्च ध्वान्तश्च धूनिश्च साहस्वांश्चाभियुग्वा च विक्षिपः स्वाहा। ॐ अग्निगुं हृदये नाशनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं यज्ञा। ॐ शरं मतस्नाभ्यामीशानमन्युना महादेवमन्तः पर्शव्येनोग्रन्देवं वनिष्ठुना वसिष्ठहनुः शिङ्गिनी कोशाभ्याम्। ॐ उग्रं लोहितेन मित्रगुं सौव्रत्येन रुद्रं दौर्वृत्येन इन्द्रं प्रकीडेन मरुतो बलेन साधयान् प्रमुदा। भवस्य कण्ठयः गुं रुद्रस्यान्तः पाशं महादेवस्य यकृच्छर्वस्य वनिष्ठुः पशुपतेः पुरी तत्। इति अष्टाध्यायी रुद्रे सप्तमोऽध्यायः।